हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकषिः जामिखुं गिरिशन्तहस्ते बिभर्ग्यस्तवे शिवाङ्गिरत्रतां कुरु माहिग्गोंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छाभदामसि यथा नः सर्वमिज्जगदयक्ष्मग्गो सुमना असत अद्य वोचदधिवक्ता प्रथमो दैव्यो भिखक अह्योश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचिः परासुव असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलाः जे चैनघो रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखाग्गोहेड इमहे असौ जो सर्पति नीलग्रीवो विलोहिताः पूतैनं गोपा अदर्शनन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः भ्रमुञ्च धन्वनस्त्वमुभयोरात्न्योर्जाम्ब जाश्च ते हस्त इखवाः पराता भगवो भव विज्यन्तनोः कवर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गदिः जाते हेतर्मी दुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज इखोदस्तवारे अस्मन्निधेहितं वा अवतत्य धनुष्ट्वग्गो सहस्राक्षसते खुदे निशीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भगं मान उक्षन्तमुत मान उक्षितं मानोऽब्धिः पितरं मोत मातरं मानः प्रियास्तन्वोर्द्ररीरिखः मानस्तोगे तनये मान आयुखि मानो गोकुमानो अश्वेखोरीरिखः मानोभिरान्द्रुद्रभामिनो बधिरेह विक्मन्ताः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शखपिञ्जराय त्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनिन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौकदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय
क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन अव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुदिमते तस्कराणां पतये नमो नमः श्रेकागिद्भ्यो जिघाघुंसद्भ्यो उष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरुद्भ्यो विक्रान्तानां पतये नमः नम उष्णे क्षीणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वागिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नम आभ्यादिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गर्सेभ्यो गर्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रेभ्यः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः श्वनिभ्यो मृगयुभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीदुष्टमाय चेखुमते च नमो ऋष्वाय च वामनाय च नमो बृहते च बर्हियसे च नमो वृद्धाय च सवृधे च नमो गृहाय च प्रथमाय च नम आशवे च जिराय च नमः शीघ्राय च शीभ्याय च नम उर्म्याय च वसवन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुखेणाय च शूरधाय च नमः शूराय च वभेदिने च
नमो बिल्मिने च कवचिने च नमो भर्मिणे च बारूधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वीद्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो बर्ख्याय च बर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो घ्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्प्याय च फेन्याय च नमः सिकत्याय च प्रवह्जाय च नमः किघ्घोशिलाय च क्षयणाय च नमः कापर्दिने च पुलस्तये च नम ईरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्जाय च नमो हृदज्जाय च निवेक्प्याय च नमः काट्याय च गह्वरिष्ठाय च नमः शुक्याय च हरित्याय च नमः पाग्गुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम उर्व्याय च सूर्व्याय च नमः पार्णाय च पार्णशदाय च नम उद्गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इक्षुकृद्भ्यो दानकृद्भ्यश्च वो नमो नमो वः गिरिकेभ्यो देवानाघोरदगेभ्यो नमो बेचिन्वत्केभ्यो नमो भिक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेखां पशूनां माभिर्मारोङ्गमोचनः किञ्चना ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरा महेमतिः जथाशमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्नना तुरम् जाते रुद्रशिवा तनुः शिवा विश्वाः भेखजी शिवा ऋतस्य भेखजितया नो मृडजीवसे परिणो रुद्रस्य हेतुर्व्रणक्तु परित्वे कस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुक्वमीढ्वस्तोकायतनयाय मृड मे दुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदाघहि विकीर्द्रविलोहितनमस्ते अस्तु भगवः जास्ते सहस्रगो हेतयोन्यमस्वन्निपवन्तु ताः
सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाग्र्यधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधि ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः इति कण्ठादिवग्घो रुद्रा उपश्रिताः ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि जे वृक्षे खोशखपिञ्जरा नीलग्रीवाभिलोहिताः ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि जे पथां पथि रक्षय ऐलव्यदा आयुर्जुधाः ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रेकाहस्तानि खङ्गिणः ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि जेन्ने कुब्बिविद्यन्ति पात्रे कुप्पिबतो जनान्न ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि ज एतावन्तश्च भूयाग्गुंसश्च दिशो रुद्राभितस्थिरे ते खाग्गुं सहस्रयोजनेव धन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे खाम्बरेखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्द्विक्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे खाम्बात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोर्दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्द्विक्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्याञ्जे खामन्दमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्द्विक्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः